क्रीं नमः ओम नेत्रे नमः क्रीं क्रीं नमः दक्षिण कर्णे नमः क्रीं क्रीं ओम ऐं क्रीं नमः ओम कर्णे नमः क्रीं क्रीं नमः दक्षिण नेत्रे नमः भं क्रीं भं वक्रे नासाय नमः भं क्रीं नेत्रे नेत्राय नमः ओम आं क्रीं आं ललाटे नमः आं क्रीं आं मुखविट्टे नमः आं क्रीं वक्रे नमः ओम ऐं उद्रे नमः ओम ऐं क्रीं अदित्ये नमः आं क्रीं आं मस्तके नमः आं क्रीं आं मुखे नमः आं क्रीं दक्षिण आं मूले नमः आं क्रीं दक्षिण नेत्रे नमः क्रीं दक्षिण नेत्रे नमः दक्षिण कर्णे नमः क्रीं वाम कर्णे नमः क्रीं दक्षिण नासाय नमः क्रीं वाम नासाय नमः क्रीं दक्षिण गंडे नमः क्रीं वाम गंडे नमः क्रीं उष्टे नमः क्रीं अग्रे नमः क्रीं उद्रे नमः क्रीं दक्षिण क्रीं मस्तके नमः क्रीं मुखे नमः क्रीं दक्षिण बाहु मूले नमः क्रीं उपास्ये नमः क्रीं मणि मध्य नमः बाहु मूले नमः क्रीं उपास्ये नमः क्रीं मणि मध्य नमः क्रीं अंगुली अंगे नमः क्रीं उपास्ये नमः क्रीं वाम कंधे नमः ओम क्रीं गिरधाय मुखे नमः ओम क्रीं गिरधाय दक्षे नमः क्रीं गिरधाय वाम कंठे नमः वाम गिरधाय दक्षिण पाद गृहे नमः क्रीं गिरधाय वाम कर्णे नमः क्रीं गिरधाय दक्षिण कर्णे नमः क्रीं वाम कंधे नमः क्रीं वाम उपास्ये नमः क्रीं दक्षिण कंधे नमः क्रीं गिरधाय नमः क्रीं उद्रे नमः क्रीं नागे नमः क्रीं विष्टे नमः क्रीं वाम पार्श्वे नमः क्रीं दक्षिण पार्श्वे नमः क्रीं वाम पाद मूली अग्रे नमः क्रीं नव अवली मूले नमः क्रीं गुरुभ्यो नमः क्रीं जामुने नमः क्रीं कुलते नमः